शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत्सर्वविघ्नोपशान्तये ॐ ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्या युद्धाय समुपस्थितम् देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य प्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुकृष्यम् सनातनम् येन सर्वाङ्गलीनुपत्सा समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् दयावहम् जपे नित्यम् अक्षयम् परमम् शुभम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम्

आतपि मण्डले मृत्युः पिङ्गलः सर्वदापनः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु नमः पूर्वा पश्चिमायाद्रये नमः ज्योतिर्गणानाम् पतये दिनादिपतये नमः जया यज्ञा भद्रा या हर्यस्वाया नमो नमः नमो नमस्सा श्राम्सा आदित्या या नमो नमः नमः बुद्धया वीरा या सारंगदा नमो नमः नमः मातमा प्रभो दार्या माता नमो नमः ब्रह्मेश्वराचुतेश्वरा सूर्याय या भास्वते सर्वभक्षाया रावणा या वपुष्यर्महा तमोघ्नाय निमग्नाय शत्रुघ्नायत्मने देवाय ज्योतिषाम् पतये नमः तप्तचमीकराभाय हरये विश्वकर्मणे नस्तमोभिनिघ्नाय रपये लोकसाक्षिणे नाशयत्येष वैभूतम् तथैव सृजप्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति భూత పరినిష్టిత్రైోత్రిణ క్రతూనా ఫలమే చాని కృత్యాకే సర్వేసరవి ప్రభు ఏనమాప కాయేషు చీర్తయన్ పురుష కిత్ నాది రాగవా పూజస్వైనేకాగ్రో దేవేవం एतत्त्रिगुणम् दत्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् एवम् यदागतम् एतच्छुप्ते भवत्त नारयामासुप्रेतो राघवप्रयतात्मवान् आदित्यम् प्रेक्ष जराजम्याशुचिर्भूता रा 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 य वी जवान रावणं प्रेक्ष भुजपात्मा दयार्थं समपागमतु सर्वयज्ञेन महता मदेतस्य कृतो भवतो अथ अलवी लबदन निरीक्ष रामं मुदितमनात् परमं निशिचरपति संशयं विदित्वा सुरांगम मध्यगतो वचश्वरेति हरि